శ్రీవారి ఛానల్ ప్రేక్షక మహాశైలకు స్వాగతం శ్రీ ధన్వంతరి అష్టోత్తర శతనామావళి ఓం ధన్వంతరయే ఓం హరయే నమ దేవ ప్రార్థనా సాధకాయ నమః ॐ प्रभवे नमः ॐ निर्विकल्पाय नमः ॐ निस्समानाय नमः ॐ मन्दस्मितमुखाम्बुजाय नमः ॐ आञ्जनेयप्रापितार्द्रये नमः ॐ पार्श्वस्थविनतासुताय नमः निमग्नमन्दरधराय नमः ॐ कर्मरूपिणे नमः ॐ बृहत्तनवे नमः ॐ नीलकुञ्चितकेशान्ताय नमः ॐ परमाद्भुतरूपधृते नमः ॐ कटाक्षवीक्षणाश्वस्थवासुकये नमः ॐ सिंहविक्रमाय नमः ॐ स्मर्तृहृद्रोगहरणाय नमः ॐ महाविश्वं सम्भवाय नमः ॐ प्रेक्षणीयोत्पलश्यामाय नमः युर्वेदाधिदैवताय नमः ॐ देवाय नमः ॐ किरीटान्वितमस्तकाय नमः ॐ नवयौवनसम्पन्नाय नमः नक्रकुण्डलसंशोभिश्रवणद्वयश्कुलये नमः ॐ दीर्घपीवरदोर्दण्डाय नमः ॐ कम्बुग्रीवाय नमः ॐ अम्बुजेक्षणाय नमः ॐ चतुर्भुजाय नमः शङ्कधराय नमः ॐ चक्रहस्ताय नमः ॐ वरप्रदाय नमः ॐ सुधापात्रोपरिलसादाम्र पत्रलसत्कराय नमः ॐ शतपद्याढ्यहस्ताय नमः कस्तूरी तिलकाञ्चिताय नमः ॐ सुकपोलाय नमः ॐ सुनासाय नमः ॐ सुन्दरभ्रूलताञ्चिताय नमः ॐ स्वुलीतलशोभाढ्याय नमः जत्रवे नमः ॐ महाहनवे नमः ॐ दिव्याङ्गलसद्भावहे नमः ॐ केयूरपरिशोभिताय नमः विचित्ररत्नखचितवलयध्वयशोभिताय नमः ॐ समोलसत्सुजान्तासाय नमः ॐ अङ्गुलीयविभूषिताय नमः ॐ लक्ष्मीसमर्पितोत्पुल्लकञ्जमालालसद्गलाय नमः लक्ष्मीशोभितवक्षस्काय नमः ॐ वनमालविराजिताय नमः ॐ नवरत्नमणिक्लुप्तहारशोभितकन्धराय नमः ॐ हीरनक्षत्रमालादिशोभारञ्जितमुखाय नमः ॐ वीरजोम्बरसंविताय नमः ॐ विशालोरसे नमः ॐ पृदुश्रवसे नमः ॐ निम्ननाभये नमः ॐ सूक्ष्मममध्याय नमः ॐ स्थूलजङ्घाय नमः ॐ निरञ्जनाय नमः ॐ सुलक्षणपदाङ्गुष्ठाय नमः ॐ सर्वसामुद्रिकान्विताय नमः ॐ अलक्तकारक्तपादाय नमः ॐ मूर्तिमध्वार्तिपूजिताय नमः ॐ हयग्रीवाय नमः ॐ कोटिमन्मद सङ्काशाय नमः ॐ सर्वावयवसुन्दराय नमः ॐ लक्ष्मीशोभिताय नमः ॐ पुष्पवर्षणसंयुक्तगन्धर्वकुलसेविताय नमः ॐ शङ्कतोर्यमृदङ्गादिसुवादित्राप्सरोवृताय नमः ॐ विश्वक्सेनादियुक्पार्श्वाय नमः ॐ सनकादिमुनिस्तुताय नमः ॐ समीक्षिताय नमः ॐ साशङ्कसम्भ्रमति समीडिताय नमः ॐ नमनोन्मुखदेवादिमौलिकरत्नसत्पदाय नमः ॐ दिव्यतेजपुञ्जरूपाय नमः ॐ सर्वदेवहितोत्सुकाय नमः ॐ स्वनिर्गमक्षुब्धदुग्धवारशये नमः ॐ दुन्धुभिस्वनाय नमः गन्धर्वगीतापदानश्रवणोत्कमहामनसे नमः ॐ निष्किञ्चनजनप्रीताय नमः ॐ भवसम्प्राप्तरोगहृते नमः ॐ अन्तर्हितसुधापात्राय नमः महात्मने नमः ॐ मायिकाग्रण्ये नमः ॐ रूपाय नमः ॐ सर्वस्त्रीशुभलक्षणाय नमः ॐ मदमत्तेभगमनाय नमः ॐ सर्वलोकविमोहनाय नमः ॐ स्रंसन्निविग्रन्थिबन्दास्तकदिव्यकराङ्गुलये नमः ॐ रत्नदर्वीलसिद्धास्थाय नमः ॐ देवदैत्यविभाकृते नमः न्यासाय नमः ॐ वचंकाय नमः ॐ देवामृतप्रदात्रे नमः ॐ परिवेषणहृष्टदिये नमः उन्मुखोन्मुख दैत्येन्द्रेन्द्र ॐ उन्मुखोन्मुखदैत्रेन्द्रेन्द्रदन्तपङ्क्तिविभाजकाय नमः ॐ पुष्पवत्सु विनिर्दिष्ट विनिर्दिष्टराहुरक्ष शिरोहराय नमः ॐ पश्चाद्गतिविधायकाय नमः अमृतालाभ नमः ॐ गरुत्मद्वाहनारूढाय नमः ॐ सर्वेशस्तोत्र संयुताय नमः ॐ स्वस्वाधिकार शक्र पूजिताय नमः ॐ मोहिनीदर्शनायतास्थानुचित्तविमोहकाय नमः ॐ शची स्वाहादिक्पालकपत्निमण्डलसन्नुताय नमः ॐ वेदान्तवेद्यमहिम्ने नमः ॐ सर्वलोकैकरक्षकाय नमः ఓం ఓం ఇది శ్రీ ధన్వంతరి అష్టోత్తర శతనామావళి ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా మాకు తెలుసు